श्रीसत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तिष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगो विप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च सत्यनारायणं विष्णुमीशं भजे संकटे संहरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादिशर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानि शुष्काणि सर्वाणि वै इन्धनानि शुष्काणि सर्वाणि वै। श्रीनारायणकवचं राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान्
क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भयागते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वशु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखयादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं शर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाशान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्चाशात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद् दयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद्
गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि ब्रह्मत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथावतसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णयचूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रे पिशाचविप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्योऽभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयान् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत्
राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुध्वन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनानन्यपतत्सद्यः स विमानो ह्यवाक्षिराः शबालखिल्यवचना दस्थीन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान्। श्रीमद्भागवत महापुराणे नारायण वर्म कथनम। जय जय श्री नारायणार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। अदितिकृतं विष्णुस्तोत्रम् अदितिरुवाच नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसंभूति संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासिहस्ताय नमः कनकरेतसे तथात्मज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय सारङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगद्यश्च दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्यैतदखिलं जगत् तस्मै समस्तजगता ममराय नमो नमः। आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तैर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सञ्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्त्यखिलाधार मीशानमजमव्ययं न पुनर्जन्ममरणं प्राप्नुवन्ति नमामि तं यो यज्ञो यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरं गीयते सर्ववेदेषु वेदविद्भिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भवप्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तम्भपर्यन्तं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहं
योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहं यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभं पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहं यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययं यद्येतत् सत्यमुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्यन्तां मे मनोरथाः सत्येन तेन सकलाः पूर्यन्तां मे मनोरथाः। वामनपुराणे अदितिकृतं विष्णुस्तोत्रम संपूर्णम। गुरुवार के दिन भगवान विष्णु जी का यह सर्वशक्तिशाली माता अदिति के द्वारा की हुई स्तुति, इस स्तोत्र को श्रवण करने से आपके सकल मनोरथ सिद्ध होंगे। आप पाठ अवश्य श्रवण करें और यदि चैनल में नए हैं तो चैनल को सब्सक्राइब कर लें, वीडियो शेयर करें, लाइक करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। मिलते हैं अगले वीडियो में। जय श्री राम। श्री सत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तिष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगो विप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रिया सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे
येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादिशर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै इन्धनानीव शुष्काणि सर्वाणि वै। श्रीनारायणकवचं राजोवाच यया गुप्तः सहस्राक्षः सबाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भयागते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वशु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखयादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं शर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः शविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नम इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्डधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः
रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वरताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्चाशात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद् दयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बोद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेह कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राह्न उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथावतसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिन्ध्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथ प्रेतमात्रे पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्योऽभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः
सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुध्वन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनानन्यपतत् सद्यः स विमानो ह्यवाक्षिराः शबालखिल्यवचना दस्थीन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान्। श्रीमद्भागवत महापुराणे नारायण वर्म कथनम। जय जय श्री नारायणार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। अदितिकृतं विष्णुस्तोत्रम् अदितिरुवाच नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसंभूति संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासिहस्ताय नमः कनकरेतसे तथा त्वमज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय सारङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगद्यश्च दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो
लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्यैतदखिलं जगत् तस्मै समस्तजगता ममराय नमो नमः। आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे। यः प्रवृत्तैर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते। यस्तु सञ्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे। ये पश्यन्त्यखिलाधार मीशानमजमव्ययं न पुनर्जन्म मरणं प्राप्नुवन्ति नमामि तं। यो यज्ञो यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरं। गीयते सर्ववेदेषु वेदविद्भिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः। यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भवप्रतिष्ठाय नमस्तस्मै महात्मने। आब्रह्मस्तम्भपर्यन्तं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहम्। योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं। मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहम्। यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभं पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहम्। यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययम्। यद्येतत् सत्यमुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्यन्तां मे मनोरथाः। सत्येन तेन सकलाः पूर्यन्तां मे मनोरथाः। वामनपुराणे अदितिकृतं विष्णुस्तोत्रं संपूर्णम्। गुरुवार के दिन भगवान विष्णु जी का यह सर्वशक्तिशाली माता अदिति के द्वारा की हुई स्तुति, इस स्तोत्र को श्रवण करने से आपके सकल मनोरथ सिद्ध होंगे। आप पाठ अवश्य श्रवण करें और यदि चैनल में नए हैं तो चैनल को सब्सक्राइब कर लें, वीडियो शेयर करें, लाइक करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। मिलते हैं अगले वीडियो में। जय श्री राम। श्री सत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तिष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगो विप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमा यस्य वामे सदा
यः प्रसन्नाननो भाति भव्यश्च सत्यनारायणं विष्णुमीशं भजे सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत्प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादिशर्विष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै इन्धनानीव शुष्काणि सर्वाणि वै। श्रीनारायणकवचं राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भयागते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वशु
न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याध्वरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्चाशात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद् दयशीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्जनान्ताद् बलो गणात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बोद्धस्तु पाखण्डगणप्रमादात् कल्किः कलेहकालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आशङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्रयीशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि ब्रह्मत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमासु कक्षं यथावत सखो हुताशः
गदेशनिस्पर्शनविस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धनप्रमथप्रेतमात्री पिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं क्षतचन्द्रछादय द्विषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्योऽभ्य एव च शर्माण्डेतानि भगवन्नाम रूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुदिक्षुर्ध्वमदः समन्ता दन्तर्बहिर्भगवान्नारसिंहः प्रहापयान् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य सञ्जसा येन दंसितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कहिर्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ स मरुध्वन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र दुजक्षयः गगनानन्यपतत् सद्यः स विमानो ह्यवाक्षिराः शबालखिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राचे सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेशुरान् त्रैलोक्यलक्ष्मीं बुभुजे
विनिर्जित्य मृधेशुरान्। श्रीमद्भागवत महापुराणे नारायण वर्म कथनम। जय जय श्री नारायणार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। अदितिकृतं विष्णु स्तोत्रम् अदितिरुवाच नमः कृत्यार्तिनाशाय नमः पुष्करमालिने नमः परमकल्याणायादिवेधसे नमः पंकजनेत्राय नमः पंकजनाभये नमः पंकजसंभूति संभवायात्मयोनये श्रियः कान्ताय दान्ताय दान्तदृश्याय चक्रिणे नमः पद्मासिहस्ताय नमः कनकरेतसे तथात्मज्ञानयज्ञाय योगिचिन्त्याय योगिने निर्गुणाय विशेषाय हरये ब्रह्मरूपिणे जगच्च तिष्ठते यत्र जगतो यो न दृश्यते नमः स्थूलातिसूक्ष्माय तस्मै देवाय सारङ्गिणे यं न पश्यन्ति पश्यन्तो जगदप्यखिलं नराः अपश्यद्भिर्जगद्यश्च दृश्यते हृदि संस्थितः बहिर्ज्योतिरलक्ष्यो यो लक्ष्यते ज्योतिषः परः यस्मिन्नेव यतश्चैव यस्यैतदखिलं जगत् तस्मै समस्तजगता ममराय नमो नमः। आद्यः प्रजापतिः सोऽपि पितॄणां परमः पतिः पतिः सुराणां यस्तस्मै नमः कृष्णाय वेधसे यः प्रवृत्तैर्निवृत्तैश्च कर्मभिस्तु विरज्यते स्वर्गापवर्गफलदो नमस्तस्मै गदाभृते यस्तु सञ्चिन्त्यमानोऽपि सर्वं पापं व्यपोहति नमस्तस्मै विशुद्धाय परस्मै हरिमेधसे ये पश्यन्त्यखिलाधार मीशानमजमव्ययं न पुनर्जन्ममरणं प्राप्नुवन्ति नमामि तं यो यज्ञो यज्ञपरमैर्युज्यते यज्ञसंस्थितः तं यज्ञपुरुषं विष्णुं नमामि प्रभुमीश्वरं गीयते सर्ववेदेषु वेदविद्भिर्विदां गतिः यस्तस्मै वेदवेद्याय नित्याय विष्णवे नमः यतो विश्वं समुद्भूतं यस्मिन् प्रलयमेष्यति विश्वोद्भवप्रतिष्ठाय नमस्तस्मै महात्मने आब्रह्मस्तम्भपर्यन्तं व्याप्तं येन चराचरं मायाजालसमुन्नद्धं तमुपेन्द्रं नमाम्यहं योऽत्र तोयस्वरूपस्थो बिभर्त्यखिलमीश्वरः विश्वं विश्वपतिं विष्णुं तं नमामि प्रजापतिं मूर्तं तमोऽसुरमयं तद्विधो विनिहन्ति यः रात्रिजं सूर्यरूपे च तमुपेन्द्रं नमाम्यहं यस्याक्षिणे चन्द्रसूर्यौ सर्वलोकशुभाशुभं पश्यतः कर्म सततं तमुपेन्द्रं नमाम्यहं यस्मिन् सर्वेश्वरे सर्वं सत्यमेतन्मयोदितं नानृतं तमजं विष्णुं नमामि प्रभुमव्ययं यद्येतत् सत्यमुक्तं मे भूयश्चातो जनार्दन सत्येन तेन सकलाः पूर्यन्तां मे मनोरथाः सत्येन तेन सकलाः पूर्यन्तां मे मनोरथाः। वामनपुराणे अदितिकृतं विष्णुस्तोत्रम संपूर्णम। गुरुवार के दिन भगवान विष्णु जी का यह सर्वशक्तिशाली माता अदिति के द्वारा की हुई स्तुति
इस स्तोत्र को श्रवण करने से आपके सकल मनोरथ सिद्ध होंगे। आप पाठ अवश्य श्रवण करें और यदि चैनल में नए हैं तो चैनल को सब्सक्राइब कर लें, वीडियो शेयर करें, लाइक करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को दबाएं। मिलते हैं अगले वीडियो में। जय श्री राम।